परिवारे सर्वकार्य अनुकूलता सिद्ध्यर्थम आरोग्य दृढ़गात्र वज्र शरीराभिवृद्ध्यर्थम लोकक्षेमार्थम श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थम कल्याण महोत्सवम आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु गोविंदा
समृतकं हितं पावमानेर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्तयने स्वदोघाह्यघृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेषु मृतकम् इदं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मः प्राजापत्यं पवित्रं शतोऽद्यामगुं हिरण्मयं तेन ब्रह्मविदो भयं भूतं ब्रह्म पुणेमहे इन्द्रसुनीते सह मा पुनातो सोमस्वस्त्या वरुणः समेच्य यमो राजा प्रवृणाभिः पुनातु मः यातवेदामोर्जयन्त्या पुनातो भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातु भेषजं षण्णो अस्तद्विपदे षञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः आपोहिष्ठामयो भुवस्तान ऊर्जेदधातना महेरणाः यचक्षसे यो वशिवत मोरसस्तस्य भाजयते गणाः उषतेरेव मातराः तस्मा अरङ्गमामवो यस्य क्षयाः यजिन्वधा आपो जनयथा जनः मित्रसज्जा सृज्या पृथिवीं भूमिं सुजातं जातवेदसमयक्ष्माय त्वा सज्ञसृजामि प्रजाभ्यः रुद्रासज्ञसृज्या पृथिवीं बृहज्योतिस्समेधिरे तेषां भानुरजस्रयुच्छुक्रो देवेषु रोचते सज्ञसृष्टां वसोभिरुद्रेब्धिरे कर्मण्यामृतं हस्ताभ्यां ऋद्वें कृत्वा सेने बाले कृणोतु तान् सेने बाले सोऽङ्कपर्दासो पुरेरासोपसा सातुभ्यामदिते मह्योऽखान्दधातु हस्तयोः मुखां कृणोतु शक्त्या बाहुभ्यामदेदर्धिया माता पुत्रं यतोपस्थे साग्निम्बे पार्थो गर्भः मखस्य शिरोऽसि वसावस्त्वा कृण्वन्तु गायत्रेण छन्दसाङ्गिरस्वध्रुवासे पृथिव्यासे धारयामय प्रजाज्ञ तायस्पोषं गौपत्यज्ञ सुजातमखस्य शिरोऽसि वसावस्त्वा कृण्वन्तु गायत्रेण छन्दसाङ्गिरस्वध्रुवासे पृथिव्यासे धारयामय प्रजाज्ञ राजस्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय रुद्रास्त्वाः कृण्वन्तोत्रेष्टोभेन छन्दसाङ्गिरस्वध्रुवास्सन्तरिक्षमसे धारयामय प्रजाज्ञ राजस्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय धारयामय प्रजाज्ञ राजस्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय ध्रुवासे पृथिव्यासे
धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय आदित्यास्त्वा गृह्णन्तो जागतनच्छन्दसाङ्गिरस्वध्रुवासिद्यौरसि धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय रुद्रास्त्वाहा कृण्वन्तोत्रैष्टोभनच्छन्दसाङ्गिरस्वध्रुवास्यन्तरिक्षमसि धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय आदित्यास्त्वाहा कृण्वन्तो जागतनच्छन्दसाङ्गिरस्वध्रुवासिद्यौरसे धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय आदित्यास्त्वा विश्वे त्वा देवा वैश्वानरा कृण्वन्त्वानुष्टुभेनच्छन्दसाङ्गिरस्वध्रुवासि दिशोऽसे धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय आदित्यैरास्नास्यदिष्टबिलं गृह्णातो कृत्वा यसामहे मुखां रण्मये योने मग्नये पुत्रेभ्यः प्रायच्छददे श्रपयानिते वसावस्त्वाधोपयन्तो गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वाधोपयन्तो त्रेष्टोभेन छन्दसाङ्गिरस्वत् आदित्यास्त्वाधोपयन्तो जागतेन छन्दसाङ्गिरस्वद्विश्वे त्वा देवा वैश्वानराधोपयन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत् इन्द्रस्त्वाधोपयतो वरुणस्त्वाधोपयतो विष्णुस्त्वाधोपयतु मखस्य शिरोऽसि वसावस्त्वा कृण्वन्तो गायत्रेण छन्दसाङ्गिरस्वध्रुवासे पृथिव्यासे धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय रुद्रास्त्वाहा गृह्णन्तो त्रैष्टोभेनच्छन्दसाङ्गिरस्वध्रुवास्यन्तरिक्षमसि धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय आदित्यास्त्वाहा कृण्वन्तो जागतेन छन्दसाङ्गिरस्वध्रुवासिद्यौरसे धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय विश्वे त्वा देवा वैश्वानरा कृण्वन्त्वानुष्टुभेन छन्दसाङ्गिरस्वध्रुवासि दिशोऽसे धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवीर्यज्ञ सजातान्यजमानाय आदित्यैरास्नास्यदिष्टबिलं गृह्णातो कृत्वा यसामहे मुखां रण्मये योने मग्नये पुत्रेभ्यः प्रायच्छददे श्रपयानिते वसावस्त्वाधोपयन्तो गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वाधोपयन्तो त्रैष्टोभेन छन्दसाङ्गिरस्वत् आदित्यास्त्वाधोपयन्तो जागतेन छन्दसाङ्गिरस्वत्
स्वाहा कृण्वन्तु ध्यायत्रेण छन्दसाङ्गिरस्वद्रुद्रा स्वाहा कृण्वन्तु त्रैष्टोभेन छन्दसाङ्गिरस्वत् आदित्या स्वाहा कृण्वन्तु जागतेन छन्दसाङ्गिरस्वत् विश्वे त्वा देवामीश्वनरा कृण्वन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत् इन्द्रस्वाधोपयतु वरुणस्वाधोपयतु विष्णुस्वाधोपयतु आदितिष्ट्वा देवे विश्वदेव्यावती पृथिव्या सदर्थे अङ्गिरस्वत्खानत्ववटा देवानां त्वा पत्नीर्देवेर्विश्वदेव्यावती पृथिव्या सदर्थे अङ्गिरस्वदभिन्ददामुखे परोत्रेष्ट्वा देवेर्विश्वदेव्यावती पृथिव्या सदर्थे अङ्गिरस्वच्छ्रापयन्तोऽघे स्वा देवेर्विश्वदेव्यावती पृथिव्या सदर्थे अङ्गिरस्वत्पचन्तोऽघे जनाय स्वाच्छन्नपत्रा देवेर्विश्वदेव्यावती पृथिव्या सदर्थे अङ्गिरस्वत्पचन्तोऽघे मित्रस्य दर्शने धृतो वो देवस्य सानसे द्युम्नं चित्रश्रवस्त्वमम् देवस्त्वा सवितोत्पापतु स्वपाने स्वं गुरे स्वबाहुरुतशक्त्या अव्यधमाना पृथिव्यामाशा दिश आपृणा उत्थाय बृहते भवोदोतिष्ठध्रुवा त्वं मेत्रैतान्ता उखां परे दधाम्यभित्य येषामाभेदि वसवस्त्वाच्छन्दन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रा स्वाच्छन्दन्तु त्रेष्टोभेन छन्दसाङ्गिरस्वत् आदित्या स्वाच्छन्दन्तु जागतेन छन्दसाङ्गिरस्वत् विश्वे त्वा देवावैश्वानरा आच्छन्दन्त्वानुष्ठुभेन छन्दसाङ्गिरस्वत् आगोतिमग्निं प्रयुजज्ञ स्वाहा मनो मेधामग्निं प्रयुजज्ञ स्वाहा चित्तं विज्ञातमग्निं प्रयुजज्ञ स्वाहा वाचो विधृतिमग्निं प्रयुजज्ञ स्वाहा प्रजापतये मनवे स्वाहाग्नये वैश्वानराय स्वाहा विश्वो देवस्य नेतुर्मर्तो पुरेतसख्यं विश्वो राययेषोऽध्यदित्यं नम्रणेत पुष्यसे स्वाहा वासुभित्था वासुरेषां धृष्णवीरयस्वसो अग्न्यश्चेदङ्कारिष्यथः दृग्ः स्वदेव पृथिवी स्वस्तया आसुरे माया स्वधया कृतासे दुष्टं देवेभ्य इदमस्तु हव्यमनिष्टा त्वमुदेहि यज्ञे अस्मिन् न सर्पिरासुतिप्रत्नः तावरेण्यः सहसस्पुत्रो अद्भुतः परस्य अधिसंवतो वारां अभ्यातरा यत्राहमस्मि तां अवा परमस्य परावतो रोहिदश्म इहा गाहे पुरेष्य पुरप्रियोऽग्ने त्वन्तरा मृधाः
यदग्ने कानि कानि च दाते दारो निदध्मसे सर्वं तदस्त्वते घृतं दज्जोषस्वयवेक्ष्या यदत्योपजिह्वे गायत्वम्रो आदि सर्पदे सर्वं तदस्तुते सज्जोषस्वयवेक्ष्या अहरहर प्रायावम्भरन्तो स्वाय वतिष्ठदे गासमस्मै रायस्पोषेण समिषामदन्तोऽग्नेमाते प्रतिवेशारिषामा नाभा पृथिव्या सामिदाने अग्नौ रायस्पोषाय बृहते हवामहे पुरेश्य पुरप्रियोऽग्ने त्वन्तरामृधाः यदग्ने कानि कानि च दाते दारो निदध्मसे सर्वं तदस्तुते घृतं दज्जोषस्वयवेक्ष्या यदत्योपजिह्वे गायद्वम्रो आदिसर्पदे सर्वं तदस्तुते घृतं दज्जोषस्वयवेक्ष्या अहरहर प्रायावम्भरन्तो स्वाय वतिष्ठते घासमस्मै रायस्पोषेण समिषामदन्तोऽग्नेवमाते प्रतिवेशारिषामः नाभा पृथिव्या समिदाने अग्नौ रायस्पोषाय बृहते हवामहे इरं मदं बृहदुग्धं यजत्रं जेतारमग्निं प्रतनासु सहिं यास्तेना अभेत्वारे राव्यादिने उगन उत यस्तेना ये च तस्करास्ताग्नस्ते अग्नेऽपि दधाम्यास्य दग्ष्ट्राभ्यां मलिं लोञ्जम्भेस्तस्करां उत अनभ्यागस्तेनान् भगवस्तागस्त्वखाद सुखादितान् ये जनेषु मलिं लवस्तेना सत्तस्करापणे ये कक्षेष्वगायवस्तागस्ते दधामि जम्भायोः यो अस्मभ्यमराधीयाद्यश्च नो द्वेषादे जनाः निन्दाद्यो अस्मान् धिप्साच्च सर्वन्तम् अस्मसाकुरु सग्गसेतं मे ब्रह्म सग्गसेतं वीर्यं बलम् सग्गसेतं क्षत्रं जिष्णु यस्याहमस्मि पुरोहितः
उदेशां बाहो आतिरमुद्वर्चो अथो बलम् क्षिणामि ब्रह्माणामित्रानुन्नायामि स्वाहम् अन्नापतेन्नस्य नो देह्यनमेवस्य सुष्मिनोः प्रप्रादातारं दारिष ऊर्जन्माधेहि द्विपदे चतुष्पदे विश्वकर्मणे स्वाहा पुनस्त्वादित्या रुद्रावसावस्समिन्धतां पुनर्ब्रह्माणो वसुनेथ यज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तो यजमानस्य कामा स्वाहा दृशो रुक्म उर्व्याव्यद्योद्वर्मर्षमायुश्रिये रुचानः अग्निरमृतो अभवत्पयो भर्यदे नन्द्यौरजनयत्सुरेताः नक्तोषसा समनसा विरोपेधापये ते शिशुमे कग्नसमीची यावाक्षमा रुक्मो अन्तर्विभाति देवा अग्न्यन्धारयन् रविणोदाः विश्वारूपाणि प्रतिमुञ्चते कविप्रासावेद्भद्र द्विपदे चतुष्पदे विनाकमख्यत्सवितावरेण्यो न प्रयाणमुषसो विराजते स्वपर्णोऽसि गरुत्माग्नस्रवृत्ते शिराः गायत्रं चक्षुर्बृहद्रथन्तरे पक्षौ स्तोमा आत्मा छन्दाग्न्यस्यङ्गानि यजो अग्निशिनामा सामदे तनोर्वामदेव्यै यज्ञा यज्ञयं पुच्छ धिष्णा सफाः सुपर्णोऽसि गरुत्मान् दिवं गच्छ स्वपदः विष्णोक्रमोऽसि सपत्नः गायत्रं छन्द आरोह पृथिवी मनुविक्रमस्व विष्णोक्रमोऽस्यभिमातिः श्रेष्ठो भञ्छन्द आरोह अन्तरिक्षमनुविक्रमस्व विष्णोक्रमोऽस्य राति यतो हन्ता जागतं छन्द आरोह देवमनुविक्रमस्व विष्णोक्रमोऽसि शत्रो यतो हन्ता नष्टो छन्द आरोह दिशो न विक्रमस्व अक्रन्ददग्न्यस्तनयन् निबध्यो क्षाम रेरेहद्विरुधः समञ्जन् सद्यो जज्ञानो विहेमिद्धो अक्षदारोदसी भानुना भात्यन्तः अग्नेभ्यावर्तन्नभिमानिवर्तस्वायुषा वर्चसा प्रजया धनेन सन्या मेधया आर्या पोषेण अग्ने अङ्गिरः सदन्ते संतावृतः सहस्रन्त उपावृधाः अधा पोषस्य पोषेण पुनर्न नष्टमाकृधि पुनर्न रयिमाकृधि पुनरोर्जा निवर्तस्व पुनरग्न इषायुषा पुनर्नः पाह्यग्नः सह रय्या निवर्तस्वाग्निपिण्डस्वधारया विश्वप्स्न्या विश्वतस्परे आत्वाहर्षमन्तरभोध्रुवस्तिष्ठावे जाजले विषत्वा सर्वा
वाञ्छन्त्वमात्वद्राष्ट्रमधिग्रसत् उदुत्तमं वरुणपासामस्मदवाधमं विमध्यमग्र श्राद्धायाम् अथा वयमादित्यव्रते दवानागसो अदितये स्यामा अग्रे बृहन्नुषसामोर्ध्व अस्तान्यर्जगन्वान् तमसो ज्योतिषागात् अग्निर्भानुनारुषदा स्वङ्गा जातो विश्वा सद्मान्यप्राह हग्शोदिषद्वसोरन्तरिक्षस धोता वेदिषदते धर्तुरोणसत् ऋषद्वारसदृतसद्यो मसदब्जा गोजारतजा अद्रजारतं बृहत् सेदत्वं मातुरस्य उपस्थे विश्वान्यग्न वयुनानि विद्वान् मैनान् तपसामार्चिषाभिषोचे तन्तरस्याग्नशुक्रज्योतिर्विभाषे अन्तरग्नरुचा त्वमुखाया सदने स्वे तस्यास्त्वज्ञहरासातपञ्जात वेद शिवो भवा शिवो भूत्वामह्यमग्न अथो ओसेद शिवस्त्वां शिवा कृत्वादिशः सर्वा स्वयोनिमिहासदः यत्सम्भूतं भूतं चित्राख्येत्वप्रभानाभान् सम्भान् ज्योतिष्माग्रस्तेजस्वानाथमग्रस्तपन्नमितपन्न रोचनो रोचमान शोभन शोभमान कल्याणः
ప్రియము గలదానికి తెనగును సౌఖ్యములు నయము గలదానికి నమ్ము లోకము దయగలదానికి దైవమైన తోడవును దయగలదానికి దైవమైన తోడవును నియతి కలదానికి నెరవేరు పనులు నియతి కలదానికి నెరవేరు పనులు నెరవేరు పనులు ఇట్టి గుణవంతురాలు ఈయల వేణంగా ఇట్టి గుణవంతురాలు ఈయల వేణంగా గుట్టుగలదానికి కోరికే ఫలించును ఇట్టి గుణవంతురాలు ఈయల వేణంగా प्रथमं यज्ञे अग्निरस्मद्वितीयं परे जातवेत्वोः तृतीयम् अप्सुनृमणः अजस्रमिन्धान एनं जरते स्वाधीः विद्मादेः अग्ने त्रधात्रयाणि विद्मादे धाम बिभृता पुरुत्रा विद्मादे नाम परमं गुह यद्विद्मादमुत्संयता आजगन्था समुद्रे त्वा नृमणा अप्सन्तर्नृचक्षा ईथे दिवो अग्न ऊर्ध्वन् तृतीये त्वा रजसे तस्थे वाग्नसमपापस्थे महिषा वर्धन्
అక్రం దదగ్న్యస్తనయం నివద్యో క్షమ రేరేహద్భేరుదస్సమంజన్న సద్యో జజ్ఞానో విహేమిద్ధో అక్షదారోదసి భానునాభాత్యంతః ఓం పూర్ణాహుతిముత్తమాంజహతి సర్వం వై పూర్ణాహుతిః సర్వమేవాప్నోతి అథో ఇయం వై పూర్ణాహుతిః అస్యామేవ ప్రతిష్టతి ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ స్వాహా ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు రంగైన విల్జామరలు వీవ మాంగల్యలీల సొంపగు జవరాలు మాంగల్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ప్రబల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ రంభాది సతులెల్ల చేరి రంభాది సతులెల్ల చేరి
ఎదుట గంభీర గతులను మీరా రంభాది సతులెల్ల చేరి